चित्कारेण दृश्यमानेन दृष्णुना तदिन्द्रेण जायत साधुवं जुदो नर इको हस्तेन वृष्ण स इको हस्तैः सनिगङ्गे विर्भासि सगुं स्रष्टा सायोध इन्द्रो गणेन सगुं सृष्टाजित सोमपावा उषरधिव्राधन्वा प्रतिहीनीलग्रीवो विलोहितः उतैनङ्गोपा अदृशन्नुदार्ज सदृष्टो मृडयाति नः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीलुके अतो जे अस्य सर्वानो हन्तेभ्यो करन्नमः प्रमुञ्चधन्वनस्त्वमुभयोराज्ञोर्नमः जास्यते हरिखवा पराता भगवो वप धनुः गपधिनो विसल्यो बाणवामुत अनेसन्नस्य जा इहव आहुरस्य निगङ्गधिः जाते तिर्मीनुष्टमस्ते बहो वते धनु त्वयास्मान् स्वतस्त्वमयस्मया परिभुजा परिधे धन्वनो हेतिरस्मान् वेदतो विश्वतः मातो तवारे अस्मन्निधे मनाय च नमो प्रियते च परिहीयसे च नमो वृद्धाय च सवृदे नमो व्याय च प्रथमाय च नमः आसवे च जिराय च नमः शीघ्राय च शीभ्याय च नमः ऊर्म्याय च वस्वन्याय नमो नादेयाय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो जगन्याय च बुध्न्याय च नमः शोभ्याय च प्रतिसज्जाय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय च वसन्याय च नमः पूर्वजाय च खल्याय च नमो भण्याय च कक्षाय च